श्रीमन्महागणाधिपतये नमः। श्रीगुरुभ्यो नमः। श्रीसरस्वत्यै नमः। हरिः ओम्। अस्य श्रीविश्वावसुनाम संवत्सरस्य उत्तरायणे शिशिरऋतो फाल्गुणमासे शुक्लपक्षे अद्य चतुर्दश्यां वासराद्वासरस्तु इंदुवासरे अधिदिवसनक्षत्रे आश्लेषानक्षत्रे महानक्षत्रे शततारानक्षत्रे कुंभस्थिते श्रीसूर्ये कर्कस्थिते चंद्रे मिथुनस्थिते देवगुरौ मीनस्थिते शनेषु शेषेषु गृहेषु यथा यथा स्थानानि तत्सु अतिकण्डनाम योगे वणिजनामकरणे एवं गुणविशेषणविशिष्टायां शुभतिथौ तिथेश्च श्रियमाप्नोति वारातायुष्यवर्धनं नक्षत्राद्धरते पापं योगाद्रोगनिवारणं करणात्कारसिद्धिं च पञ्चाङ्गफलमुत्तमम् इत्येतानि स्मरन् नित्यं गङ्गास्नानफलं लभेत। शुभं ब्रूयात्। लोकाः समस्ताः सुखिनो भवन्तु। सर्वे जनाः सुखिनो भवन्तु। श्रीकृष्णार्पणमस्तु। हरि ओम। स्वस्ति।